वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्याहरामि। इदं त्रयोदशपत्रं पाठ्यः ग्रन्थः लघुशब्देन्दुशेखरः कारकप्रकरणम्। अत्र कारकप्रकरणस्य त्रीणि सूत्राणि आधृत्य अधुना चर्चा क्रियते। प्रथमं सूत्रम् इत्थंभूतलक्षणे, द्वितीयं सूत्रं भवति संज्ञोन्यतरस्यां कर्मणि, तृतीयं सूत्रं हेतौ इति। पाठस्य मुख्यांशाः एवं भवन्ति। इत्थंभूतलक्षणे इति सूत्रं व्यर्थम् इति शङ्का, तस्याः समाधानं च। कमण्डलुपाणिः छात्रम् अद्राक्षीत् इत्यत्र कथं न तृतीया इति शङ्का, तत्समाधानं च। संज्ञोन्यतरस्यां कर्मणि इति सूत्रस्य अर्थविवेचनम्। हेतोः स्वरूपं करणस्य स्वरूपं फलमपि इह हेतुः। आदौ इत्थंभूतलक्षणे इति सूत्रार्थः विवेच्यते। प्रथमम् उपक्रमः। विधिसूत्रमिदम् अनेन सूत्रेण तृतीया विभक्तिः विधीयते। लक्ष्य-लक्षण भावमात्र विवक्षायाम् अनेन तृतीया विभक्ति, अन्यथा करणे तृतीया स्यात्। प्रयोगं दृष्ट्वा पाणिनिना व्यवस्था कृता। जटाभिः तापसः इत्यत्र करणत्वात् तृतीया सिद्ध्यति। हेतौ तृतीयापि प्राप्नोति, परन्तु लोके लक्ष्य लक्षण भाव बोधनाय एतादृश प्रयोगो दृश्यते। अतः सूत्रमिदं प्रणीतं पाणिनिना। आदौ सूत्रार्थः उपस्थाप्यते। अनेन एतेन वा प्रकारेण इत्थम् इदमः थमुः इति सूत्रेण थाल प्रत्ययस्य अपवादः थमु प्रत्ययो विहितः। इत्थं शब्दः प्रकर्ता मात्र परः। प्राप्त्यर्थकात् भूधातोः कर्तयक्त प्रत्यये भूत इति रूपं निष्पन्नं प्राप्तः इत्यर्थः। इत्थं भूतः इत्थं भूतः कर्मत्व विभक्त्यन्तेन इत्थं शब्देन भूत शब्दस्य समासः लक्ष्यते। अनेन इति लक्षणं ज्ञापकम् इत्यर्थः। इत्थं भूतस्य लक्षणम् इत्थं भूतलक्षणम्। तस्मिन् इत्थं भूतलक्षणे इति षष्ठी तत्पुरुष समासः। कर्तृकरणयोः तृतीया इति सूत्रात् तृतीया पदम् अनुवर्तते। अतएव किंचित् प्रकारकं प्राप्तस्य लक्षणे तृतीया स्यात् इति सूत्रार्थः प्रतिपादितः दीक्षितेन। अस्य सूत्रस्य उदाहरणं प्रस्तूयते। जटाभिः तापसः इत्यत्र जटा लक्षणं भवति। जटाद्वारा व्यक्तेः तापसत्वं लक्षितं भवति। तापसत्वात् इत्थं भूतं विद्यते। अतः इत्थं भूतलक्षणे इति सूत्रेण लक्षणवाचकात् जटाशब्दात् तृतीया विधीयते।
जटा ज्ञाप्य तापसत्व विशिष्ट इत्यर्थ। एवंच स्वज्ञानजन्य ज्ञान विषयत्वं अस्ति। तथा जटा ज्ञानजन्य ज्ञान विषयत्वं तापसत्वं तद्वान् इत्यर्थ। अत्र जटा तापसयोः लक्ष्य लक्षण भाव संबंधो भवति। इत्थं भूत लक्षणे इति सूत्रं व्यर्थम इति शंका आगच्छति। जटाभिः तापसो ज्ञातः इति अर्थे ज्ञान क्रियायां जटा इति करणम्, अतः करणत्वात् जटाभिः इत्यत्र कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया सिद्ध्यति। तेन इत्थं भूतलक्षण इति सूत्रं व्यर्थम इति शंका उदेति। अथवा केषाञ्चित् मतेन ज्ञापकत्व स्थापकत्व उत्पादकत्व भेदेन हेतोः त्रैवेद्यम् अत्र सूत्रे गृह्यते। अतः जटाभिः इत्यत्र हेतौ तृतीया सिद्धा। जटाभिः तापसः इत्यत्र करणत्वात् अथवा हेतुत्वात् तृतीयायाः साधुत्वे इत्थं भूतलक्षण इति सूत्रं किमर्थं पाणिनिना प्रणीतम् इति शंका। अधुना समाधानं क्रियते। अत्र करणत्व अविवक्षायां लक्ष्य लक्षण भाव मात्र विवक्षायां तृतीया विधानार्थं सूत्रमिदं प्रणीतं पाणिनिना। लक्षणस्य करणत्वेन अविवक्षायां संबंधत्वेन विवक्षायां षष्ठी विभक्ति ही प्राप्ता। षष्ठी विभक्तिं प्रवाद्य तृतीया विधानार्थम इत्थं भूतलक्षण इति सूत्रम आवश्यकम्। कमंडलुपाणिं छात्रम् अद्राक्षित् इत्यत्र कमंडलु शब्दात् कथं तृतीया न स्यात् इति शंका। कमंडलुः पाणौ यस्य इति विग्रहे बहुव्रीहि समासे कमंडलुपाणिः इति पदं निष्पन्नम्। अत्र पाणिस्थेन कमंडलुना व्यक्तेः छात्रत्वं लक्षितम्। अतः इत्थं भूतलक्षणे इति सूत्रेण कमंडलुपदात् कथं तृतीया न स्यात् इति शंका उत्थापिता। अधुना समाधानम् उपस्थाप्यते। यत्र लक्षणस्य साक्षात् कथनं न भवति तत्र लक्षणवाचि शब्दस्य तृतीया न भवति। कमंडलुपाणिः इति पदघटकं कमंडलुपदं लक्षणं। कमंडलुपाणिः छात्रः लक्ष्यः। अत्र लक्षणात् लक्ष्यस्य पृथक् उपस्थितिः न भवति। अतः लक्षणवाचकात् कमंडलुपदात् तृतीया न भवति। अर्थात समस्त पदघटकात् लक्षणवाचकात् पदात् तृतीया न भवति इति दीक्षितादीनाम् आशय। अत्र लक्षणस्य समासे अंतर्भावत्वात् लक्षणस्य कथनं न भवति अपितु सामान्य कथनं भवति। समासे लक्षणस्य कमंडलु शब्दस्य
पदार्थैकदेश रूपेण उपस्थितिः भवति। अतः कमण्डलुपदात् तृतीया न भवति इति समाहितम्। समास विधानात् पूर्वं तृतीया स्यात् इति पुनरपि शंका उत्थापिता। कमण्डलु पाणिः इत्यत्र समास विधानात् पूर्वं लक्षणवाचकात् कमण्डलु पदात् तृतीया भवतु। एवं च समास विधानान्तरं सुपधातु प्रातिपदिकयोः इति सूत्रेण सुपः लुक् स्यात् इति शंका। नेक्स्ट अत्र समाधानं क्रियते। समास विधानात् परं कमण्डलु भवति लक्षणम्, समासात् पूर्वं तस्य लक्षणत्वेन ज्ञानं न भवति। अतः समास विधानात् पूर्वं इत्थं भूतलक्षण इति सूत्रस्य प्रवृत्त्यभावात् तृतीया न प्राप्नोति। समास विधान अनन्तरं लक्षणवाचकात् कमण्डलु शब्दात् समागतायाः तृतीयायाः प्रातिपदिक अवयवत्वमेव नास्ति। अतः तृतीया विभक्तेः लुक् न संभवति। एतेन अनुमीयते यत् यत्र लक्षणवाचकस्य पदस्य पृथक् उपस्थिति तत्र इत्थं भूतलक्षण इति सूत्रेण तृतीया विधीयते इति कयट दीक्षितादीनां मतम्। अत्र विषये नागेशमतं विवेच्यते। नागेशमते कमण्डलुयुक्त पाणिरूपस्य कमण्डलुपाणित्वस्य लक्षणत्वं कमण्डलुपाणित्वस्य एव लक्षणवाचकत्वम् इति नागेशेन उक्तम्। कमण्डलुपाणिः इति पदस्य छात्रेण साकं समानाधिकरण्यात् प्रथमा विभक्तिः प्राप्ता। कमण्डलुपाणित्वेन छात्रः लक्षितो भवति। अतः अनेन सूत्रेण तृतीया स्यात्। प्रातिपदिक अवयवत्वाभावात् तृतीया विभक्तिः न प्राप्नोति इति यदुक्तं तदपि न समीचीनम्। तन्मध्यपतित न्यायेन तद विशिष्टस्य प्रातिपदिकत्वेन ग्रहणात् प्रातिपदिक अनवयवक्त उक्तिः असंगता स्यात्। अतः लुक् स्यातेव। अत्रार्थे भाष्य प्रमाणं प्रस्तूयते। अनोर्लक्षण इति सूत्रभाष्ये सकृद असौ कमण्डलुपाणि छात्रो दृष्टः तस्य तदेव लक्षणम् इति। तदेव कमण्डलुपाणित्वम् एव इति भाष्ये उक्तम्। यदि कमण्डलुपदस्य लक्षणत्वं स्यात् तदा स एवेति वदेत्। तन्मध्यपतित न्यायेन समुदाय अवयवत्व स्वीकारातेव भाष्यकारेण नरमन्य इत्यादौ इजन्तस्य उतरपदत्वाय पूर्वं सुपलुकि उपन्यस्यास्य आमः सुपो धातु प्रातिपदिकयोः इति सूत्रेण प्राप्तस्य लुकः वारणम् अम्विधान सामर्थ्येन विहितम्। अर्थात् आत्मानं नरं मन्यते इति विग्रहे नरे आम् उपपदे मन् धातुः खस् प्रत्ययो भवति। तत्र श्यन् विकरणे गुणे
पररूपे नृ अम मन्य इत्यत्र षष्ठी उपपद समासे विभक्ति लुकिक नृमन्य इति जाते सुप सदृशस्य अम प्रत्ययस्य तन्मध्यपतित न्यायेन प्रातिपदिक अवयवं स्वीकृत्य सुपधातु इति सूत्रेण प्राप्तस्य लुकः विधान सामर्थ्यात् वारणं कृतम्। यदि कयटादीनां मते लुक् न प्राप्नोति तदा विधान सामर्थ्यात् इति भाष्यकारस्य उक्ति असंगता स्यात्। अर्थात कयटादीनां मते कमंडलु पदम कमंडलु पाणिपदम भवति लक्षणवाचक। अत्र कयटनागेशयोः मतभेदः वर्तते। कमंडलु पदात् तृतीया भवेत् अथवा कमंडलु पाणिपदात् तृतीया। कयटस्य मते कमंडलु पदात् एव तृतीया प्राप्ता, परंतु समासात् तृतीया विभक्ति न भवति। नागेशः भवति न केवलं कमंडलु पदं लक्षणवाचकं किंतु कमंडलु पाणि इति पदं लक्षणवाचकम्। अतएव कमंडलु पाणि शब्दात् तृतीया भवेत्। अयमेव भेदः। इत्थं सूत्रं व्याख्यातम्। अधुना पाठस्य सारांशः उपस्थाप्यते। इत्थं भूतलक्षणे इति विधिसूत्रम्। इत्थं शब्दः प्रकर्ता मात्रपरः प्राप्त्यर्थकात् भूधातोः कर्तरि अक्तप्रत्यये भूतः इति। जटाभिः तापस इत्यत्र जटतापसयोः लक्ष्यलक्षणभाव संबंधः। जटाभिः तापसो ज्ञातः इत्यत्र करणे तृतीयापि प्राप्नोति। करणत्व अविवक्षायां लक्ष्यलक्षण विवक्षायाम् अनेन सूत्रेण तृतीया। कमंडलु पाणिं छात्रम् अवद्राखीत् इत्यत्र कमंडलु शब्दात् तृतीया न भवति। समासात् पूर्वं तस्य लक्षणवाचकत्वाभावात्। यत्र लक्षणात् लक्ष्यस्य पृथक् उपस्थितिः तत्रैव अनेन सूत्रेण तृतीया। नागेशमते कमंडलु पाणि शब्दात् तृतीयापत्तिः स्यात्। अधुना द्वितीयं सूत्रं भवति संयोन्यतरस्यां कर्मणि। अस्य सूत्रस्य व्याख्यानं क्रियते। आदौ उपक्रमः विकल्पेन तृतीया विभक्ति विधानाय इदं सूत्रं प्रणीतं पाणिनिना। यस्य कर्मसंज्ञा भवति तस्य कर्मणि द्वितीया इति सूत्रेण अनुक्ते कर्मणि द्वितीया विभक्ति भवति। उक्ते कर्मणि अभीते प्रथमा इति वार्तिकेन प्रथमा विधीयते। अधुना सूत्रार्थः विवेच्यते। संपूर्वकः ज्ञा संज्ञा तस्य संज्ञः संज्ञः षष्ट्यन्तं पदम् अन्यतरस्यां विभक्ति प्रतिरूपकम् अव्ययम् कर्मणि सप्तम्यन्तम् अनविहिते इत्यस्य अधिकारो वर्तते। एवंच कर्तृकर्णयोः तृतीया इति सूत्रात् तृतीया इति पदम् अनुवर्तते। अत्र संपूर्वकः ज्ञा अवबोधन इति धातुः गृह्यते, परन्तु जनि प्रादुर्भावे इति धातोः ग्रहणं न भवति। यतोहि अस्य धातोः अकर्मकत्वात्
कर्म नास्ति। संपूर्वकात् ज्ञाधातुः आतुश्च उपसर्गे कः इति सूत्रेण क प्रत्यये आलोपश्च भवति। एवं च संपूर्वकात् ज्ञाधातुश्च कर्मवाचकात् प्रातिपदिकात् विकल्पेन तृतीया भवति इति सूत्रार्थः निष्पन्नः। अत्र कर्मत्व शक्तिरेव तृतीयार्थः। सूत्रस्य उदाहरणं प्रस्तूयते। पित्रा पितरं वा संजानीते। अत्र वाक्ये पुत्रः इति कर्तृपदम् अध्याह्रियते। संपूर्वकस्य ज्ञाधातुः संप्रतिभ्याम् अनाध्याने इति सूत्रेण आत्मनेपदं विधीयते। अतः संजानीते इति रूपं निष्पन्नम्। उत्कंठापूर्वकं स्मरणम् इति अर्थ। पितृशब्दस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा भवति। कर्मणः अनुक्तत्वात् पितृशब्दात् द्वितीया। अतः पुत्रः पितरं संजानीते इति संज्ञोन्यतरस्यां कर्मणि इति सूत्रेण वैकल्पिक तृतीया पक्षे पुत्रः पित्रा संजानीते इति। अत्रापि पितृकर्मकं ज्ञानम् इति अर्थः। पितुः संज्ञाता इति तु षष्ठी। संज्ञाता इति कृदन्तपदयोगे पितुः इत्यत्र तृतीया द्वितीया च भवति। परन्तु षष्ठ्याः परत्वात् तृतीयायां द्वितीयां च बाधित्वा कर्तृकर्मणः कृते इति सूत्रेण षष्ठी भवति। षष्ठी विभक्तिः द्वितीया विभक्तिं बाधते, तृतीया विभक्तिम् अपि बाधते परत्वात्। तदनन्तरं तृतीयं सूत्रं भवति हेतौ। तद्विषये चर्चा क्रियते। आदौ उपक्रमः हेतौ इति विधिसूत्रम्। अनेन सूत्रेण तृतीया विभक्तिः विधीयते। हेत्वर्थे पंचमी विभक्तिरपि भवति। एतदर्थं विभाषा गुणे स्त्रियाम् इति सूत्रं पाणिनिना प्रणीतम्। गुणे हेतौ स्त्रीलिंगे पंचमी वा स्यात् इति सूत्रार्थः। हेतौ सूत्रेण नित्या तृतीया भवति, परन्तु विभाषा गुणे स्त्रियाम् इति सूत्रेण विकल्पेन पंचमी भवति। एवं च स्त्रीलिंगान्त शब्दे पंचमी न भवति। अयम् एव भेदः। पाणिनिना तत्प्रयोजक हेतुश्च इति सूत्रेण हेतुसंज्ञापि विहिता। तस्याः कर्तृसंज्ञापि भवति। अतः अत्र सूत्रे हेतुपदेन शास्त्रीय हेतुः न स्वीक्रियते। अधुना सूत्रार्थः विविच्यते। हेतौ इति सप्तम्यन्तं पदम् एकपदात्मकं सूत्रम्। कर्त्रे करणयोः तृतीया इति सूत्रात् तृतीया इति पदम् अनुवर्तते। हेत्वर्थे तृतीया स्यात् इति सूत्रार्थः सम्पन्नः। अत्र लौकिकः हेतुः गृह्यते, किन्तु तत्प्रयोजक हेतुश्च इति सूत्र विहितस्य हेतु संज्ञकस्य ग्रहणं न भवति। अर्थात
कृत्रिम हेतु संज्ञायाः ग्रहणं करणीयम्। सूत्रे चकार ग्रहणात् कर्तृसंज्ञायाः अपि विधानं विद्यते। अतः कर्तृकरणयोः तृतीया इति सूत्रेण कर्तृत्वादेव तृतीया सिद्धा। अतः हेतुरिह कारणम् इति नागेशेन लघुशब्देन्दुशेखरे प्रतिपादितम्। हेतुरिति सूत्रम् व्यर्थम् इति शंका। दंडेन घटः क्रियते इत्यत्र घटस्य उत्पत्तौ दंडस्य करणत्वं वर्तते। लोके हेतुकरणयोः पर्यायवाचकत्वम् अस्ति। अतः कर्तृकरणयोः तृतीया इति सूत्रेण हेत्वर्थी अपि तृतीया विधानं संभवति। अतः हेतौ इति सूत्रं व्यर्थम् इति शंका गच्छति। अत्र समाधानं क्रियते। वस्तुतः व्याकरणशास्त्रे हेतुकरणयोः भेदो वर्तते। हेतुः भिन्नः करणं च भिन्नम्। हेतुना करणस्य ग्रहणं न भवति, अथवा करणेन हेतोः ग्रहणं न भवति। हेतुः भवति व्यापकः, करणं च व्याप्यम्। अनयोः अर्थान्तरत्वात् हेतौ इति सूत्रेण तृतीया विभक्तिः विधीयते। हेतोः स्वरूपम् उपस्थाप्यते। द्रव्यादि साधारणं निर्व्यापार साधारणं च हेतुत्वम्। द्रव्य गुण क्रियाणां यः उत्पादकः साधकः स हेतुः। तत्र सर्वत्र विद्यमानं साधारणं हेतुत्वम्। निर्व्यापार साधारणम् अपि हेतुत्वम्। निर्गतः समाप्तः व्यापारः क्रिया यस्मात् तत्र साधारणम् इत्यर्थः। सव्यापार भवतु अथवा व्यापार रहितः यः द्रव्य गुण क्रिया प्रति सव्यापारः निर्व्यापारो वा सन् कारणं साधनं भवति स हेतुः। करणस्य स्वरूपं विविच्यते। क्रियामात्र विषयं व्यापार नियतं करणत्वम्। क्रियामात्रस्य यः जनकः अवश्यं व्यापारवान् तस्य करणत्वं सिद्धम्। अर्थात् क्रियायुक्तस्य सव्यापारस्य च करणत्वं स्वीक्रियते। यथा बाणेन हतः इत्यत्र बाणस्य गमन व्यापारत्वम् अस्ति। हनन क्रियायाः जनकत्वम् अपि वर्तते। अतः बाणस्य करणत्वं सिद्धम्। हेतुकरणयोः भेदोऽपि प्रदर्शितः भर्तृहरिणा। द्रव्यादि विषयो हेतुः कारकं नियतक्रमम् अनाश्रिते तु व्यापारे निमित्तं हेतुरिष्यते इति वाक्यपदीये उक्तम्। द्रव्य विषये हेतुत्वस्य उदाहरणं प्रस्तूयते। दंडेन घटः इति। दंड हेतुको घटः इत्यर्थः। दंडः घटरूप द्रव्यस्य जनकः। घट निर्माणे दंडः हेतुः। अत्र दंडे व्यापार अस्तु मास्तु वा तत्र दंडस्य साक्षात् क्रियान्वयित्वाभावेन करणत्वं नास्ति।
दंडे व्यापार सत्वेपि क्रियाजनकत्वं नास्ति। अतः हेतुभूत घटस्य हेतौ इति सूत्रेण तृतीया विधीयते। तेन दंडेन घटः इति प्रयोगः सिद्ध्यति। गुण विषये हेतुत्वस्य उदाहरणं प्रस्तूयते। कोपेन रक्तः इति कोप हेतुक रक्तवान् इत्यर्थः। पुण्येन गौरवर्णः इत्यपि गुणस्य उदाहरणम्। अत्र गौरवर्णः गुणः तस्य समुत्पादकं पुण्यं। पुण्यस्य अदृष्ट विशेषत्वात् तस्य उत्पत्तौ यागादिकारणम्। पुण्यं व्यापारवत् न भवति। अतः पुण्यपदात् हेतौ इति सूत्रेण तृतीया भवति। क्रिया विषये हेतुत्वस्य उदाहरणम्। पुण्येन दृष्टो हरिः। दर्शन क्रियायाः हेतुः पुण्यं। पुण्यस्य निर्व्यापारत्वम्। अतः हेतौ इति सूत्रेण तृतीया विहिता। पुण्येन दृष्टो हरिः इति वाक्ये पुण्यस्य निर्व्यापारत्वात् करणं न भवति। सिद्धान्तकौमुद्यां वृत्तौ लिखितम् अस्ति फलमपि इह हेतुः। अस्याः पंक्तेः कः आशयः इति विषये विचारः क्रियते। अत्र सूत्रे हेतुपदेन फलस्यापि ग्रहणं भवति। अत्र इह पदेन हेतौ इति सूत्रं विवक्ष्यते। फलमपि इह हेतुः इति उक्तम्। इह नाम हेतौ इति सूत्रे। अतः फलं तृतीयार्थः। यद्यपि फलं क्रियायाः पश्चात् उदेति, हेतुस्तु क्रियायाः प्राक् वर्तते। तथापि व्याख्यानात् हेतुपदेन फलं गृह्यते। फलस्य उदाहरणं भवति अध्ययनेन वसति इति। अध्ययन फलजनकः वासः इति अर्थः। गुरुकुले निवासस्य फलम् अध्ययनम्। अध्ययने निवासक्रिया भवति हेतुः। अध्ययनस्य हेतुरूप विवक्षायां हेतौ इति सूत्रेण अध्ययन शब्दात् तृतीया सिद्ध्यति। यदि हेतुः विवक्षा न करिष्यते तदा तादर्थे चतुर्थी वाच्या इति वार्तिकेन चतुर्थी विभक्ति ही स्यात्। यथा अध्ययनाय वसति, अध्ययनेन वसति, अध्ययनाय वसति। अनयोः अयमेव भेदः। यदि हेतोः विवक्षा क्रियते तर्हि अध्ययनेन वसति। यदि हेतोः विवक्षा न क्रियते तर्हि तादर्थे चतुर्थी भवति अध्ययनाय वसति इति। इत्थं हेतौ इति सूत्रं व्याख्यातम्। अधुना पाठस्य सारांशः उपस्थाप्यते। हेतौ इति विधिसूत्रम्। अनेन सूत्रेण तृतीया विभक्तिः विधीयते। अत्र सूत्रे लौकिक हेतुः गृह्यते। तत्प्रयोजक हेतुश्च इति सूत्रेण विधीयमानः शास्त्रीयो हेतुः न स्वीकृतः। अत्र सूत्रे हेतुः कारणम् इति नागेशेन उक्तम्। द्रव्यादि साधारणं निर्व्यापार साधारणं
हेतुत्वम क्रियामात्रजनकम व्यापारवत्वं च करणम अत्र सूत्रे हेतुपदेन फलस्यापि ग्रहणं भवति इति सम।